श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वती नमः। राष्ट्रीय संस्कृत संस्थानं नवदेहली। टीच युवर सेल्फ संस्कृत। संस्कृत स्वाध्यायः प्रथमा दीक्षा संभाषणम्। मित्राणां गृहागमनम्। पुत्री अम्ब मम मित्राणि आगतानि सन्ति, परिचयं कारयामि, आगच्छतु। माता आगतवती, सर्वेभ्यः नमस्कारः। पुत्री एषः रमेशः, एतस्य पिता वित्तकोशे कार्यं करोति। अत्र स्नेहा का, सा नागतवती, तस्याः अम्बायाः अस्वास्थ्यम् अस्ति। एषा दिव्या अस्माकं गृहसमीपे एव वसति। एतस्याः अम्बाम् अहं जानामि, सा प्रतिदिनं राघवेन्द्रमन्दिरम् आगच्छति। एषः आनन्दः सर्वान् सदा आनन्दयति, कक्ष्याम् अपि सर्वत्र प्रथमं स्थानं प्राप्नोति। तं किरणं जानामि। किरण, कथं मौनेन स्थितवान् भवान्? किरणः, मम किञ्चित् शिरोवेदना। पुत्री एषा मङ्गला, एषा राधा, एषा रोहिणी, एषा कविता, सा ज्योतिः। सः कः भोः अन्ते उपविष्टवान्? तस्य परिचयं वदामि। कुतः त्वरा? सः एव अस्माकं मुख्यशिक्षकस्य पुत्रः गोपालः, अस्माकं गणप्रमुखः। तस्य गुणकीर्तनं कर्तुम् एकं दिनं न पर्याप्तम्, अलम् अतिविस्तरेण। अम्ब, भवती केवलं वचनेन एव मम मित्राणि प्रेषयति उत किमपि खादितुं ददाति? अस्तु, भवती अस्माकं गृहं दर्शयतु, तावताम् अहं खाद्यं सज्जीकरिष्यामि। पुत्री मित्राणि, एषा मम माता अन्नपूर्णा, साक्षात् अन्नपूर्णेश्वरी। आगच्छन्तु, गृहं सर्वं दर्शयामि। एषः मम अध्ययनप्रकोष्ठः, एषा पाकशाला। दूरतः एव पश्यन्तु, यतः अन्तः प्रवेशः अनुमतिं विना नास्ति। एतत् प्रार्थनामन्दिरम्। वयं सर्वे प्रातः सायं च मिलित्वा प्रार्थनां कुर्मः। एषः विशालः सभामण्डपः। अत्रैव विशेषदिनेषु कार्यक्रमः भवति। एवम् अस्माकं लघुगृहं, सुव्यवस्थितगृहम्। आगच्छन्तु, उपहारं स्वीकुर्मः। धन्यास्मि। स्वस्ति।